स्वामिनः रामतीर्थस्य विचारधारा। लेखिका श्रीमती सुमित्रा सतीश, बेंगळूरु। एतत् लेखनं स्वामिनः रामतीर्थस्य 150तमस्य वर्षस्य स्मरणार्थम्। स्वामी रामतीर्थः स्वामिनः विवेकानन्दस्य समकालीनः। विवेकानन्दः उक्तवान् आसीत्, स्वामी रामतीर्थः अद्वैत वेदान्तस्य उज्ज्वलज्योतिरूपेण मार्गदर्शी भविष्यति इति। श्रीरमणमहर्षिः अपि आत्मा एव स्वामी रामतीर्थः इति उक्तवान्। स्वामी रामतीर्थः आसीत् अद्वैत वेदान्तस्य समर्थतया प्रतिपादकः। सः 370-अष्टादशशततमे वर्षे अक्टोबर् मासे 22 दिनाङ्के पश्चिम पंजाब मध्ये गुजरन्वाला मण्डले एकस्मिन् ग्रामे जन्म अलभत। सः गणितशास्त्रे स्नातकोत्तर पदवीं प्राप्य लाहोर फोर्मन् क्रिश्चियन् महाविद्यालये गणितप्राध्यापकः अभवत्। 97-अष्टादशशततमे वर्षे स्वामिनः विवेकानन्दस्य सम्पर्कः तेन प्राप्तः। तदनन्तरं सः अद्वैत वेदान्तस्य प्रवचनकारः जातः। 2019-शततमवर्षतः 2019-शततमवर्षपर्यन्तम् अमेरिका, जपान्, जर्मनी प्रभृतिषु देशेषु तेन बहूनि प्रवचनानि कृतानि। अक्टोबर् मासे 17 दिनाङ्के दीपावली दिवसे गङ्गानद्यां स्वयं प्रेरणया सः देहत्यागम् अकरोत्। तदीय विचारधाराबिन्दवः केचन अत्र सन्ति। यशसः रहस्यम्। धैर्येण स्थैर्येण च कार्ये निरतः एव मानवः यशसः रहस्यं जानाति। यः कार्यं न करोति सः जीवने यशः न प्राप्नोति। जीवनसङ्ग्रामे अलसः मानवः नश्यति एव। तादृशः समाधानेन सन्तोषेण वा जीवितुं न अर्हति। कर्म कुरु इति भगवान् कृष्णः भगवद्गीतायाम् उपदिष्टवान्। कर्म इत्युक्ते किम् इति विषये स्वामी रामतीर्थः एकं दृष्टान्तं ददाति। कश्चन दीपः, तस्य प्रकाशः भव्यः, उज्ज्वलः, दिव्यः च। दीपाय एतं प्रकाशं कः प्रददाति? दीपः निरन्तरक्रियया अहङ्कारं त्यक्त्वा प्रकाशते। यदि दीपे वर्तिः तैलं वा न भवेत् तर्हि सर्वत्र अन्धकारः स्यात्। अन्धकारः महान्, तथापि विरोधिनः अन्धकारतः दीपः पराजितः न भवति। पराजयस्य अनङ्गीकारः एव यशसः कारणम्। यः यशः इच्छति तेन दीपेन इव प्रकाशमानेन भवितव्यम्। यदि तैलं वर्तिः च एकत्र न सङ्गृह्येत तर्हि उज्ज्वला प्रगतिः न भवेत्। एवमेव अस्माभिः अपि जीवने साधनानि सङ्ग्रहणीयानि। प्रगतिः वाञ्छ्यते चेत् दैनन्दिनजीवने रक्तमांसेन युक्तस्य देहस्य दहनं करणीयम्। तदेव तपः। एतादृश्या तपस्यया एव मानवः अत्यन्त महत्तरकार्यसाधकः भवितुम् अर्हति। एषः वेदान्तस्य उपदेशः। अमेरिकादेशस्य सैन् फ्रान्सिस्को नगरे 26 दिनाङ्के जनवरी मासे 319-शततमे वर्षे कृतः उपन्यासः।
ಕಾರ್ಯಸಿದ್ಧೇಃ ರಹಸ್ಯಂ ಕರ್ಮಣ್ಯೇವಾಧಿಕಾರಸ್ತೆ ಮಾ ಫಲೇಷು ಕದಾಚನ ಇತಿ ವದತಿ ಭಗವದ್ಗೀತಾ. ಕರಣೀಯಸ್ಯ ಶ್ರಮಸ್ಯ ವಿಷಯೇ ಪ್ರಾಪ್ಯಮಾಣಸ್ಯ ಫಲಸ್ಯ ವಿಷಯೇ ವಾ ಅಧಿಕಂ ಚಿಂತನಂ ನ ಕರಣೀಯಂ. ಭವಿಷ್ಯತ್ ಕಾಲಸ್ಯ ವಿಷಯೇ ಕಾತರತಾ ಅಪಿ ಮಾ ಭವತು. ಅನ್ಯೇಷು ಸಂಶಯಂ ಮಾ ಕುರುತ. ಕರ್ಮ ಏವ ಚಿಂತಯತ ಸದಾ. ಕರ್ಮಣಃ ಫಲಂ ಕರ್ಮ ಏವ. ಗತಕಾಲಸ್ಯ ಚಿಂತನಂ ಅಕೃತ್ವ ವರ್ತಮಾನಕಾಲೇ ಅವಧಾನಂ ದಧತ. ಉದ್ಯೋಗಶೀಲತಾ ಭವತು. ಕರ್ತವ್ಯಂ ಕರ್ತವ್ಯಂ ಇತಿ ಜಪಃ ಭವತು ಸದಾ. ಉದ್ಯಮಃ ಉದ್ಯಮಃ ಇತಿ ಚಿಂತನಂ ಭವತು ಸರ್ವದಾ. ಅಯಂ ಮನೋಧರ್ಮಃ ಏವ ಸರ್ವೇಷು ಪ್ರಸಂಗೇಷು ಸಂತೋಷಭಾವೇನ ಜೀವಿತುಂ ಅವಕಾಶಂ ಪರಿಕಲ್ಪಯತಿ. ಸಸ್ಯಂ ಪಶ್ಯತ. ಸಸ್ಯವರ್ಧನಾಯ ವಾಯುಃ ಜಲಂ ಮೃತ್ತಿಕಾ ಇತ್ಯಾದಯಃ ಬಹವಃ ಸಹಕಾರಿಣಃ ಅಂಶಾಃ ಅವಶ್ಯಕಾಃ. ನಿಯತತಯಾ ಪ್ರಕೃತಿಮಾತಾ ಏತತ್ ಸರ್ವಂ ದದಾತಿ ಸಸ್ಯಾಯ. ಏವಮೇವ ಸದಾ ಸಂತೋಷಚಿತ್ತತಯಾ ಯಃ ಕ್ರಿಯಾಶೀಲಃ ಉದ್ಯಮಶೀಲಃ ಚ ಸ್ಯಾತ್ ತೇನ ಸರ್ವವಿಧಾಃ ಅಪಿ ಅವಸರಾಃ ಪ್ರಾಪ್ಯಂತೆ ಏವ. ಅತಃ ಉತ್ಸಾಹಮನೋಭಾವೇನ ಕಾರ್ಯಂ ಕರಣೀಯಂ. ತಾದೃಶಾನಾಂ ಸಾಹಾಯ್ಯಂ ಭಗವಾನ್ ಸರ್ವದಾ ಕರೋತಿ ಏವ. ಜಪಾನ್ ದೇಶಸ್ಯ ಟೋಕ್ಯೋ ನಗರೆ ಅಕ್ಟೋಬರ್ ಮಾಸೆ 7ನೇ ದಿನಾಂಕೆ 2019 ವರ್ಷೆ ಕೃತಃ ಉಪನ್ಯಾಸಃ. ಹರ್ಷಸ್ಯ ಉಲ್ಲಾಸಸ್ಯ ಚ ನಿಯಮಃ. ಸಂತೋಷೇಣ ಭವ, ಶಾಂತತಯಾ ಭವ, ಸಮಾಧಾನಚಿತ್ತಃ ಭವ ಇತ್ಯಾದೀನಾಂ ಉಪದೇಶಃ ತು ಸುಕರಃ. ಕಿಂತು ಸರ್ವದಾ ಏತೇನ ಮನೋಭಾವೇನ ಸ್ವಸ್ಯ ಜೀವನಸ್ಯ ಆಚರಣಂ ಭವತಿ ಮಹತೆ ಕಷ್ಟಾಯ. ದೇಹಭಾವೇಷು ಜೀವಭಾವೇಷು ಚ ಅತ್ಯಾಕಾಂಕ್ಷಾಯಾಃ ಕ್ಷೀಣತಾಕಾರಣೇನ ಏವ ವಯಂ ನಿರುತ್ಸಾಹಿನಃ ದುಃಖಿನಃ ಚ ಭವಾಮಃ ಇತಿ ವದತಿ ವೇದಾಂತಶಾಸ್ತ್ರಂ. ಉದರವೇದನಾ ಯದಾ ಭವೇತ್ ತದಾ ವಯಂ ಉದರವಿಷಯೇ ಅವಧಾನವಂತಃ ಭವಾಮಃ. ಏವಮೇವ ಹಸ್ತವೇದನಾ ಯದಾ ಭವೇತ್ ತದಾ ಏವ ಹಸ್ತಸ್ವಾಸ್ಥ್ಯಸಂರಕ್ಷಣಂ ಸ್ಮರ್ಯತೆ ಅಸ್ಮಾಭಿಃ. ಅತಃ ಆಧ್ಯಾತ್ಮಿಕತಯಾ ಸ್ವಸ್ಥತಾ ಭವತಿ ಚೇತ್ ಜೀವಭಾವನಾ ದೇಹಭಾವನಾ ವ್ಯಕ್ತಿಭಾವನಾ ವಾ ಅಸ್ಮಾಸು ಪ್ರಕಟಿತಾ ನ ಭವೇತ್. ದೇಹಸ್ಯ ವ್ಯಾಮೋಹಂ ಅಹಂಕಾರಂ ಅತ್ಯಾಶಾಭಾವನಾಂ ಚ ತ್ಯಕ್ತ್ವಾ ತಿಷ್ಠೇಮ ಚೇತ್ ವಯಂ ಸಮತ್ವಂ ಪ್ರಾಪ್ಯ ಪುನಃ ಸಂತೋಷೇಣ ಜೀವಿತಂ ಶಕ್ನುಯಾಮ. ಅನೇನ ಜ್ಞಾಯತೆ ಅಸ್ಮಾಕಂ ಆತ್ಮ ಏಕಃ ಏವ ಪರಮಸತ್ಯಂ ಇತಿ. ವೇದಾಂತಸ್ಯ ಪ್ರಮುಖಃ ಉಪದೇಶಃ ಅಪಿ ಅಯಂ ಏವ. ಏತಸ್ಮಿನ್ ವಿಷಯೇ ಚಿಂತನಂ ಯಃ ಕರೋತಿ ಸಹ ನಿರಂತರಂ ಸಂತೋಷೇಣ ಸಮಾಧಾನಚಿತ್ತತಯಾ ಚ ಭವಿತುಂ ಅರ್ಹೇತ್. ಅತಃ ವಯಂ ಶಾಂತಿಯುಕ್ತತಯಾ ಜೀವಿತುಂ ಪ್ರಯಾಸಂ ಕುರ್ಯಾಮ. ಅಮೆರಿಕಾದೇಶಸ್ಯ ಸ್ಯಾನ್ ಫ್ರಾನ್ಸಿಸ್ಕೋ ನಗರೆ 2019 ವರ್ಷೆ ಜನವರಿ ಮಾಸೆ 26 ದಿನಾಂಕೆ ಕೃತಃ ಉಪನ್ಯಾಸಃ. ಆತ್ಮಾ ಏವ ಬಂಧುಃ ಜಾತಸ್ಯ ಮರಣಂ ಧ್ರುವಂ ಇತಿ ಸೂಕ್ತಿಂ ಭಗವದ್ಗೀತಾಯಾಂ ಭಗವಾನ್ ಶ್ರೀಕೃಷ್ಣಃ ಉಪದಿಷ್ಟವಾನ್. ಕಿಂತು ಮರಣಶಬ್ದಸ್ಯ ಶ್ರವಣಮಾತ್ರೇಣ ಸ್ಮರಣಮಾತ್ರೇಣ ಚ ಜನಾಃ ಸ್ವಶರೀರಸ್ಯ ಕಂಪನಂ ಅನುಭವಂತಿ. ಅದ್ಯಾವಧಿ ಕಿಯಂತಃ ಮಹಾತ್ಮಾನಃ
न अभवन्। ते सर्वे मृतवन्तः एव। महाराजाः अपि मृतवन्तः। श्रीमन्तः, धीमन्तः, बलवन्तः चापि मृताः इति वयं जानीमः एव। सर्वेषां शरीराणि अपि एकस्मिन् दिने विनश्येयुः एव इति तु परमसत्यम्। शताधिकवर्षाणि जीवेम चेदपि मरणात् मुक्तिः न भविष्यति इति तु निश्चितम् एव। एतत् सत्यं ज्ञात्वा अपि मानवः दिने दिने स्वस्य कार्यक्षेत्रे अधिकारः, ऐश्वर्यं, बान्धव्यं, जनसम्पर्कः इत्यादिकं सर्वम् अपि वर्धयितुम् इच्छति। एषः मानवस्य स्वभावः। शुभकार्ये आकस्मिकतया मरणशब्दः श्रूयेत चेत् अमङ्गलम् इति चिन्तयित्वा जनाः खिद्यन्ते। मरणं निश्चितम् इति जानन्तः अपि ते अंभसि पद्मपत्रमिव न जीवन्ति। वेदान्तशास्त्रेण एतद्विषये समाधानयुक्ततया सन्देशः दत्तः। शरीरं न शाश्वतम्। मरणं शरीरस्य एव, न तु आत्मनः। आत्मनः जन्म मृत्युः चेति उभयम् अपि न भवति इति वेदान्तशास्त्रं प्रतिपादयति। अमेरिकादेशस्य सैन् फ्रान्सिस्को नगरे 16 दिनाङ्के नवेम्बर् मासे 2019 वर्षे कृतः उपन्यासः। सुखं बहिः न, अन्तः एव अस्ति। एकदा रामः एकं क्रीडन्तं लघुबालम् अपश्यत्। क्रीडन् सः बालः स्वस्य छायाम् एव अनुसरन् धावति स्म। स्वच्छायाम् अनुसृत्य अग्रे अग्रे धावति सः। छायायाः शिरः स्प्रष्टुम् इष्यते तेन, परन्तु छायायाः शिरः न प्राप्यते। किञ्चिदनन्तरं सः लघुः बालः रोदितुम् उद्यतः अभवत्। तत् दृष्ट्वा तस्य माता अवगतवती बालस्य मनसि किम् अस्ति इति। अतः सा तदीयं हस्तं तस्य शिरसि एव अस्थापयत्। लघुः बालः छायायां हस्तेन क्रियमाणं शिरसः स्पर्शं दृष्ट्वा सन्तुष्टः सन् ततः क्रीडितुम् अन्यत्र अगच्छत्। एवं स्वर्गः नरकः च अस्माकम् अन्तः एव अस्ति। शक्तिः, सन्तोषः, तृप्तिः इत्यादयः अपि अस्माकम् अन्तः एव भवन्ति, बहिः न भवन्ति। ते इति वयं सर्वे जानीयाम। अमेरिकादेशस्य सैन् फ्रान्सिस्को नगरे 17 दिनाङ्के डिसेम्बर् मासे 2019 वर्षे कृतः उपन्यासः। प्रिया प्रियता अवलम्बते मनोदशाम्। एकदा गङ्गाप्रवाहः महापूरत्वेन उद्गतः। तद्दृश्यं कुतूहलकारी विलक्षणञ्च आसीत्। गङ्गातीरं परितः बहवः वृक्षाः आसन्। एकस्य वृक्षस्य उपरि अनेके वानराः उपविष्टवन्तः आसन्। वृक्षं परितः गङ्गाप्रवाहः मन्दं मन्दम् उपरि आगतः। जलं दृष्ट्वा भयेन वानराः वृक्षस्य ऊर्ध्वभागं गतवन्तः। वानराः न अजानन् किं करणीयम् इदानीम् इति। सर्वे वानराः अन्यस्य वानरस्य साहाय्यम् अपेक्षमाणाः शाखायां तिष्ठन्ति। एकः बलिष्ठः वानरः अचिन्तयत्, सर्वेषां रक्षणं तु असाध्यम्। प्रवाहः प्रतिक्षणं वर्धमानः अस्ति। एते सर्वे मम प्रियाः एव, किन्तु ततोपि प्रियं भवति प्राणरक्षणम्। अतः आदौ मया स्वप्राणरक्षणं चिन्तनीयम् इति। एवं निश्चित्य अन्येषां वानराणां साहाय्यचिन्तनं परित्यज्य सः
ಸ್ವಯಂ ಊರ್ಧ್ವಸ್ಥಾಂ ಶಾಖಾಂ ಆರುಹ್ಯ ಉಪರಿಷ್ಟವಾನ್. ಯತ್ಕಿಮಪಿ ವಸ್ತು ಅಸ್ಮಾಕಂ ಪ್ರಯೋಜನಾಯ ಭವೇತ್ ಚೇತ್ ತತ್ ಭವತಿ ಅಸ್ಮಾಕಂ ಪ್ರಿಯಂ, ಅನ್ಯಥಾ ತು ಅಪ್ರಿಯಂ. ಜನಾನಾಂ ವಿಷಯೇ ಅಪಿ ಏವಮೇವ. ಪ್ರಿಯಃ ಅಪಿ ಜನಃ ಕದಾಚಿತ್ ಅಪ್ರಿಯಃ ಭವಿತುಂ ಅರ್ಹೇತ್. ಏತಸ್ಮಾತ್ ಜ್ಞಾಯತೆ ಪ್ರಿಯಾಪ್ರಿಯತಾ ಅಸ್ಮಾಕಂ ಮನೋದಶಾಂ ಅವಲಂಬತೆ ಇತಿ. ಅಮೆರಿಕಾದೇಶಸ್ಯ ಸ್ಯಾನ್ ಫ್ರಾನ್ಸಿಸ್ಕೋ ನಗರೆ 27 ದಿನಾಂಕೆ ಡಿಸೆಂಬರ್ ಮಾಸೆ 2019 वर्षे कृतः उपन्यासः.